వెంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. మాతృపితృసహస్రేభ్యోపి హితైషిణా వేదేనా అని దేశికులు వారు చెబుతారు. అంటే తల్లిదండ్రులు ఎలా అయితే పిల్లల యొక్క శ్రేయస్సు కోరుతారో అదేవిధంగా తత్సహస్రాదధికంగా వేదము శక్తి సామర్థ్యాలతో పాటుగా హితమును కలిగిస్తూ ఉన్నది అని. అటువంటి వేదము ఈనాడు కృష్ణ యజుర్వేదంలో చమకము అనేటువంటి ప్రశ్నను క్రమవిధితో చెబుతూ ఉన్నారు. చమకము అంటే అగ్నావిష్ణు అని ప్రారంభమవుతుంది. చమే అని వస్తూ ఉంటుంది ప్రతి మంత్రం దగ్గర కూడా, ప్రతి వాక్యం దగ్గర కూడా. చమే అంటే మే అనగా నాకు కల్పించబడుగాక అని. ప్రతి మంత్రము కూడా ఒక కోరిక. ప్రతి మనిషి కూడా ఒక ఇచ్ఛతో ఉంటాడు. కాలాన్ని బట్టి, వయస్సును బట్టి, అవసరాన్ని బట్టి ఒక్కొక్క కోరికతో ఉంటాడు. అయితే ఈ చమకము అనగా అగ్నావిష్ణు అనేటువంటి ఈ ప్రశ్న మానవాళికి ఏమి కావాలో ప్రతి దాన్ని కూడా విడవకుండా కోరుకునే విధంగా కల్పించబడింది. వాజశ్చమే అని మొదటగా ఉంటుంది. వాజము అంటే అన్నము అని. అన్నశ్చమే అని చెప్పచ్చు కదా. అంటే వాజశ్చమే అని మొట్టమొదట చెప్పడానికి కారణము అన్నము, అన్నాద్యము, వాజము అని 3 విధములు. అన్నము అంటే సాధారణంగా లభించేది. అన్నాద్యము అంటే అధికారులకు లభించేటువంటి గొప్ప విశేష పదార్థముని. వాజము అంటే రాజామాత్యులకు పోషణములతో లభించేటువంటిది, అధిక పోషకములు కలిగినటువంటి అన్నము అని. అటువంటి అన్నము లభించాలి అని వాజశ్చమే అని ప్రారంభమవుతోంది. అంటే వేదము ప్రతి మనిషికి కూడా శ్రేయస్సు కలగాలి అని ప్రతి మంత్రం దగ్గర కూడా చాలా విశేషమైనటువంటి అర్థాన్ని, ఫలాన్ని కలిగే విధంగా కోరుకుంటూ ఉన్నది. అలాగా ప్రతి మంత్రాన్ని కూడా ఇక్కడ పరిశీలిస్తే సుపథంచమే అని ఉన్నది. సుపథము అంటే వేదభాష్యం చూడాలా అంటే అవసరం లేదు. వేలాది మంది భక్తులు స్వామిని చేరుకోవడానికి ఒక మార్గం గుండా వెళుతున్నారే, అదే సుపథము. ఇక్కడ వెంకటేశ్వర స్వామి వారి యొక్క దివ్య అనుగ్రహం, ఆ యొక్క దివ్య మంగళ స్వరూపము, ఆ మూర్తిని చూడడానికి వచ్చేటువంటి భక్తులందరూ కూడా ఏ మార్గంలో వస్తున్నారో ఆ మార్గమే సుపథము. కనుక సుపథంచమే అంటే స్వామిని చేరుకునే మార్గము అని వేదభాష్యంలో ఉందా అన్నట్టుగా తోస్తూ ఉన్నది ఆ స్వామిని చూస్తూ ఉన్నగా. అలాగే సూషాచమే సుదినంచమే అనే గొప్ప మంత్రములు ఉన్నాయి. సూషాచమే అంటే స్నాన సంధ్యావందనాది యుక్త శోభన ప్రాతకాల అని. అంటే సూర్యోదయాత్ పరం లేవడం అది భాగ్యం కాదు. సూర్యోదయాత్ పూర్వమే ఆ యొక్క ఉషస్సును గాంచాలి. ఆ ఉషస్సును ఎట్లా తెలుసుకోవాలి, ఎలా దర్శించాలి అంటే స్నానం పూర్తయి సంధ్యావందనాదులు పూర్తయి అటువంటి ప్రాతకాలాన్ని కోరుకుంటూ ఉన్నాడు ఇక్కడ. కనుక ఇటువంటి శుభకామనలు సిద్ధించాలి అంటే మంత్రపూర్వకంగా కోరుకోవాలి. సాధారణంగా అందరూ కోరికలు కోరుకుంటారు, కానీ కోరికలు మంత్రపూర్వకంగా కోరుకున్నప్పుడు అవి నిశ్చయంగా ఫలాన్ని సిద్ధింపజేస్తాయి. అందుచేత సుదినంచమే అంటే యజ్ఞదాన అధ్యయనాది యుక్తం దినం సుదినం అని. ఏ రోజైతే పంచమహాయజ్ఞములు, భూతయజ్ఞం అంటే ప్రాణికోటికి ఉపకారం చేయడం, దానం తోటివారికి సహకరించడం, అధ్యయనం రోజుకి ఒక కొత్త విషయాన్ని తెలుసుకోవడం, మంచి విషయాన్ని తెలుసుకోవడం. యజ్ఞము అంటే ప్రాణికోటికి సహకరించడం, దానము అంటే తోటివారికి ఉపకరించడము, అలాగే అధ్యయనము అంటే కొత్త విషయాన్ని తెలుసుకోవడం.
వేదపరంగా చెప్పవలసి వస్తే యజ్ఞములు ఆచరించడము, దానములు చేయడము, వేదాధ్యయనాది విషయములు తెలుసుకొనుట, స్వాధ్యాయం ఆచరించుట. కనుక అసలు పాండిత్యం అంటే ఏమిటి అంటే సంవిచ్చమే అన్నారు. సంవిచ్చమే అంటే వేదశాస్త్రాది విజ్ఞానమే సంవిత్. కనుక పాండిత్యం అంటే ఏమిటి అంటే వేదశాస్త్రాది విజ్ఞానం. కనుక అటువంటి విజ్ఞాన సంబంధమైనటువంటి సమస్త మంత్రములు కూడా ఈరోజు పారాయణం జరుగుతూ ఉన్నది. కనుక సమస్త భక్తులకు కూడా స్వామివారి యొక్క అనుగ్రహం చేత సకలాభీష్ట సిద్ధి కలగాలి అని ప్రార్థన చేసుకుంటూ ఈ యొక్క పారాయణాన్ని ప్రారంభం చేస్తున్నాం. శ్రీ గురుభ్యో నమః. प्रागात् अगात् सुमत् सुमन्मे सुमदिति सुमत् मेधायि अथाहि मन्म मन्मदेवानां देवानामाशाः आशा उपवीतपृष्ठः वीतपृष्ठ इति वीतपृष्ठः अन्वेनम् एनं विप्राः विप्रा ऋषयः ऋषयो मदन्ति मदन्ति देवानां देवानां पुष्टे पुष्टे चक्रमा चक्रमा सुबन्धुम् सुबन्धुमिति सुबन्धुम् यद्वाजिनः वाजिनो दाम दाम सन्दानम् सन्दानमर्वतः सन्दानमिति सन्दानम् अर्वतो या शीर्षण्या शीर्षण्या रशना रशना रज्जुः रज्जुरस्य अस्येत्यस्य यद्वा वाघा घास्य अस्य प्रभृतम् प्रभृतमास्ये प्रभृतमिति प्रभृतम् आस्ये तृणम् तृणगुं सर्वा सर्वाता तारे ते अपि देवेषु देवेष्वस्तु अस्त्वित्यस्तु यदश्वस्य अश्वस्य क्रमिशः क्रमिशो मक्षिका मक्षिकाशा आशयत् यद्वा स्वरौ स्वरौ स्वधितौ स्वधितौ रिक्तम् स्वधितामिति स्वाधितौ रिक्तमस्ति अस्तीत्यस्ति यद्धस्तयोः हस्तयोः शमितुः शमितुर्यत् यन्नखेषु नखेषु सर्वा सर्वाता ताते ते अपि देवेषु देवेष्वस्तु अस्त्वित्यस्तु यदुवध्यम् ऊवध्यमुदरस्य उदरस्यापवाति अपवाति यः अपवातीत्यपवाति य आमस्य आमस्य क्रमिशः क्रमिशो गन्धः गन्धो अस्ति अस्तीत्यस्ति सुकृता तत् सुकृतेति सुकृता तच्छमितारः शमितारः कृण्वन्तु कृण्वन्तु
उत मेधम् मेधको श्रुतपाकम् श्रुतपाकम् पचन्तु श्रुतपाकमिति श्रुतपाकम् पचन्त्विति पचन्तु यत्ते ते गात्रादग्निना अग्निना पच्यमानादभि अभिशूलम् शूलम् निहतस्य वधावति निहतस्येति निहतस्य अवधावतीत्यवधावति मा भूम्या मा आश्रिषत् श्रिषन्मा तृणेषु देवेभ्यस्तदुषद्भ्यः उषद्भ्यो रातम् उषद्भ्य इत्युषद्भ्यः रातमस्तु अस्मृत्यस्तु ये वाजिनम् परिपश्यन्ति पक्वम् परिपश्यन्तीति परिपश्यन्ति पक्वं ये आहुः सुरभिर्निः निर्हर हरेति इति ये चार्वतः अर्वतो मागुंसभिक्षामुपासते मागुंसभिक्षामिति मागुंसभिक्षाम् उपासत उपासत इत्युपासते उतो तेषामभिगोर्तिः अभिगोर्तिर्नः अभिगोर्तिरित्यभिगोर्तिः न इन्वतु इन्वत्वितीन्वतु यन्नीक्षणम् मागस्पजन्या उखाया या पात्राणि योष्ण आसेचनानीत्यासेचनानि ऊष्मण्या अपिधाना चरूणाम् अपिधानेत्यपिधाना चरूणामङ्गाः अङ्गाः सूनाः परिभूषन्ति भूषन्त्यश्वम् अश्वमित्यश्वम् निक्रमणम् निक्रमणमिति निक्रमणम् निषदनम् निषदनमिति निषदनम् विवर्तनं यत् विवर्तनमिति विवर्तनम् यच्च पट्पीशमर्वतः अर्वत इत्यर्वतः यच्च पपौ यच्च घासिम् जघास सर्वाता ताते ते अपि देवेष्वस्तु अस्मित्यस्तु मा त्वाग्निः अग्निर्ध्वनयिद्धूमगन्धिः धूमगन्धिरिति धूमागन्धिः मोघा भ्राजन्त्यभिविक्ता जघ्रिरिति जघ्रिः इष्टम् वीतमभिगोर्तम् वषत्कृतम् अभिगोर्तमित्यभिगोर्तम् वषत्कृतमिति वषट्कृतम् तन्देवासः प्रतिगृह्णन्त्यश्वम् अश्वमित्यश्वम् यदश्वाय वासः उपस्तृणन्त्यधिवासम् उपस्तृणन्तीत्युपस्तृणन्ति अधिवासमित्यधिवासम् या हिरण्यान्यस्मै अस्मादित्यस्मै सन्दानमर्वन्तम्
सन्दानमिति संदानम् अर्वन्तम् पड्वीषम् प्रिया देवेषु देवेष्वा आयामयन्ति यामयन्तीति यामयन्ति यत्ते ते सादे महसा शूरस्य पार्ष्णिया शूरस्येति शूरस्य पार्ष्णिया वा कषया वा तुतोदेति तुतोदा सृजेव इवता ता हविषो अध्वरेषु सर्वादा तादे ते ब्रह्मणा सोदयामीति सोदयामि चतुस्त्रिंशद्वाजिनः चतुस्त्रिंशदिति त्रिंशत् वाजिनो देवबन्धोरिति देवबन्धोः वङ्क्री अश्वस्य स्वधितिः स्वधितिरिति स्वाधितिः समेति एतीत्येति अच्छिद्रा गात्रा वयुना कृणोत परुष्परुरनुघुष्य परुष्परुरिति परुः अनुघुष्येत्यनुघुष्य विशस्ता शस्तेति शस्ता एकस्त्वष्टुः स्पष्टुरश्वस्य विशस्ता द्वा विशस्तेति विशस्ता द्वा यन्तारा भवतस्तथा तथर्तुः ऋतुरित्युतुः याते ते गात्राणाम् ऋतुथा कृणोमि ऋतुथेत्युतुथा कृणोमि ताता पिण्डानाम् तातेति ताता पिण्डानाम् प्रजुहोमि यज्ञौ अग्नाविद्यग्नौ मात्वा तपत्प्रियः प्रिय आत्मा अभियन्तमित्यभियन्तम् मा स्वधितिस्तनुवः स्वधितिरिति स्वाधितिः तनुवा तिष्ठिपत्ते त इति ते माते ते गृध्रुरविशस्ता अविशस्तातिहाय अविशस्तेत्यविशस्ता अतिहाय छिद्रा अतिहायेत्यतिहाय छिद्रा गात्राण्यसिना मिथुगः करितिकः न वै वा उवेदत् एतन्म्रियसेन नरिष्यसि देवागो इदेषि पथिभिः सुगेभिः पथिभिरिति सुगेभिः हरि इति हरि ते युञ्जा पृषति अभूताम् पृषति इति पृषति अस्थाद्वादी धुरिरासभस्येति रासभस्य सुगव्यन्नः सुगव्यमिति सुगव्यम् नो वाजी स्वश्रियम् पुगुंसः स्वश्रियमिति सो अश्वियम् पुगुंसः पुत्रावुम् उत विश्वापुषगोरयिम् विश्वापुषमिति विश्वापुषम् रयिमिति रयिम् अनागास्त्वन्नः
अनागास्त्वमित्यनागाः त्वं नो अदितिः अदितिः कृणोतु कृणोतु क्षत्रं क्षत्रन्नः नो अश्वः अश्वो वनताम् वनतागो हविष्मान् हविष्मानिति हविष्मान् अग्ना विष्णु सजोषसा अग्ना विष्णु इत्यग्ना विष्णु सजोषसेमाः सजोषसेति सा जोषसा इमा वर्धन्तु वर्धन्तु वाङ्गिरः गिर इति गिरः द्युम्नैर्वाजेभिः वाजेभिरा आगतम् गतमिति गतम् वाजश्च च मे प्रसवः प्रसवश्च प्रसव इति प्रसवः च मे प्रयतिः प्रयतिश्च प्रयतिरिति प्रयतिः च मे प्रसिद्धिः प्रसिद्धिश्च प्रसिद्धिरिति प्रसिद्धिः च मे धीतिः धीतिश्च च मे क्रतुः क्रतुश्च च मे स्वरः स्वरश्च च मे श्लोकः श्लोकश्च च मे श्रावः श्रावश्च च मे श्रुतिः श्रुतिश्च च मे ज्योतिः ज्योतिश्च च मे सुवः सुवश्च च मे प्राणः प्राणश्च प्राण इति प्राणः च मे पानः अपानश्च अपान इत्यपानः च मे व्यानः व्यानश्च व्यान इति विअनः च मे सुः असुश्च च मे चित्तम् चित्तम् च मे आधीतम् आधीतम् च आधीतमित्याधीतम् च मे वाक् वाक् च मे मनः मनश्च च मे चक्षुः चक्षुश्च च मे श्रोत्रम् श्रोत्रम् च मे दक्षः दक्षश्च च मे बलम् बलम् च मे वोजः ओजश्च च मे सहः सहश्च च मे आयुः आयुश्च च मे जरा जरा च मे आत्मा आत्मा च मे तनोः तनोश्च च मे शर्म शर्म च मे वर्म वर्म च मे अंगानि अंगानि च मे स्थानि अस्थानि च मे परोगोषि परोगोषि च मे शरीराणि शरीराणि च मे महिति मे जैष्ठ्यम् च मे आधिपत्यम् आधिपत्यम् च आधिपत्यमित्याधिपत्यम् च मे मन्योः मन्युश्च च मे भावः भावश्च च मे मः अमश्च च मे अम्भः अम्भश्च च मे जेमा जेमा च मे महिमा महिमा च मे वरिमा वरिमा च मे प्रतिमा प्रतिमा च मे वर्ष्मा वर्ष्मा च मे द्राभुया
द्राघुया च मे वृद्धं वृद्धं च मे वृद्धिः वृद्धिश्च मे सत्यं सत्यं च मे श्रद्धा श्रद्धा च श्रद्धेति श्रद्धा च मे जगत् जगच्च मे धनं धनं च मे वशः वशश्च मे त्विषिः त्विषिश्च मे क्रीडा क्रीडा च मे मोदः मोदश्च मे जातं जातं च मे जनिष्यमाणं जनिष्यमाणं च मे सूक्तं सूक्तं च सूक्तमिति सूक्तं च मे सुकृतं सुकृतं च सुकृतमिति सुकृतं च मे वित्तं वित्तं च मे वेद्यं वेद्यं च मे भूतं भूतं च मे भविष्यत् भविष्यच्च च मे सुगं सुगं च सुगमिति सुगं च मे सुपथं सुपथं च सुपथमिति सुपथं च मे मरुद्धं रुद्धं च मे मरुद्धिः रुद्धिश्च च मे क्लुप्तं क्लुप्तं च मे क्लुप्तिः क्लुप्तिश्च च मे मतिः मतिश्च च मे सुमतिः सुमतिश्च सुमतिरिति सुमतिः च मे मतिरिति मे शञ्च च मे मयः मयश्च च मे प्रियं प्रियं च मे अनुकामः अनुकामश्च अनुकाम इत्यनुकामः च मे कामः कामश्च च मे सौमनसः सौमनसश्च च मे भद्रं भद्रं च मे श्रेयः श्रेयश्च च मे वस्यः वस्यश्च च मे यशः यशश्च च मे भगः भगश्च च मे द्रविणं द्रविणं च मे यन्ता यन्ता च मे धर्ता धर्ता च मे क्षेमः क्षेमश्च च मे धृतिः धृतिश्च च मे विश्वं विश्वं च मे महः महश्च च मे संवित् संविच्च संविदिति संवित् च मे ज्ञात्रं ज्ञात्रं च मे सोः सोश्च च मे प्रसोः प्रसोश्च प्रसोरिति प्रासोः च मे सीरं सीरं च मे लयः लयश्च च मे मरुतं मृतं च मे मृतम् अमृतं च मे यक्ष्मम् अयक्ष्मं च मे नामयत् अनामयच्च च मे जीवातुः जीवातुश्च च मे दीर्घायुत्वं दीर्घायुत्वं च दीर्घायुत्वमिति दीर्घायुत्वं च मे नमित्रम् अनमित्रं च मे भयम् अभयं च मे सुगं सुगं च सुगमिति सुगं च मे
मे शयनं शयनं च मे शोषा शोषा च शोषेति सो उषा च मे सुदिनं सुदिनं च सुदिनमिति सुदिनं च मे इति मे ऊर्जा च मे सोमृता सोमृता च मे पयः पयश्च च मे रसः रसश्च च मे घृतं घृतं च मे मधु मधु च मे शक्तिः शक्तिश्च च मे सपीतिः सपीतिश्च सपीतिरिति सापीतिः च मे कृषिः कृषिश्च च मे वृष्टिः वृष्टिश्च च मे जैत्रं जैत्रं च मे औद्भिद्यं औद्भिद्यं च औद्भिद्यमित्योद्भिद्यं च मे रयिः रयिश्च च मे रायः रायश्च च मे पुष्टं पुष्टं च मे पुष्टिः पुष्टिश्च च मे विभु विभु च विभुः च मे प्रभु प्रभु च प्रभुः प्रभु च मे बहु बहु च मे भूयः भूयश्च च मे पूर्णं पूर्णं च मे पूर्णतरं पूर्णतरं च पूर्णतरमिति पूर्णतरं च मे क्षितिः अक्षितिश्च च मे कूयवाः कूयवाश्च च मे अन्नं च मे क्षुद् अक्षुच्च च मे व्रीहयः व्रीहयश्च च मे यवाः यवाश्च च मे माषाः माषाश्च च मे तिलाः तिलाश्च च मे उद्गाः उद्गाश्च च मे खल्वाः खल्वाश्च च मे गोधूमाः गोधूमाश्च च मे मसुराः मसुराश्च च मे प्रियङ्गवः प्रियङ्गवश्च च मे मेणवः अणवश्च च मे श्यामागाः श्यामागाश्च च मे नीवाराः नीवाराश्च च मे इति मे अश्वा च मे मृत्तिका मृत्तिका च मे गिरयः गिरयश्च च मे पर्वताः पर्वताश्च च मे सिकताः सिकताश्च च मे वनस्पतयः वनस्पतयश्च च मे हिरण्यं हिरण्यं च मे यः अयश्च च मे सीसं सीसं च मे त्रपु त्रपुश्च च मे श्यामं श्यामं च मे लोहं लोहं च मे अग्निः अग्निश्च च मे आपः आपश्च च मे वीरुधः वीरुधश्च च मे ओषधयः ओषधयश्च च मे कृष्णपक्ष्यं कृष्णपक्ष्यं च कृष्णपक्ष्यमिति कृष्णपक्ष्यं च मे कृष्णपक्ष्यम् अकृष्णपक्ष्यं च अकृष्णपक्ष्यमित्यकृष्णपक्ष्यं
च मे ग्राम्याः ग्राम्याश्च च मे पशवः पशव आरण्याः आरण्याश्च च यज्ञेन कल्पन्ताम् कल्पन्ताम् वित्तं च मे वित्तिः वित्तिश्च च मे भूतं च मे भूतिः भूतिश्च च मे वसो वसो च मे वसतिः वसतिश्च च मे कर्म कर्म च मे शक्तिः शक्तिश्च च मे अर्थः अर्थश्च च मे एमः एमश्च च मे इतिः इतिश्च च मे गतिः गतिश्च च मे इति मे अग्निश्च च मे इन्द्रः इन्द्रश्च च मे सोमः सोमश्च च मे इन्द्रः इन्द्रश्च च मे सविता सविता च मे इन्द्रः इन्द्रश्च च मे सरस्वती सरस्वती च मे इन्द्रः इन्द्रश्च च मे पूषा पूषा च मे इन्द्रः इन्द्रश्च च मे बृहस्पतिः बृहस्पतिश्च च मे इन्द्रः इन्द्रश्च च मे मित्रः मित्रश्च च मे इन्द्रः इन्द्रश्च च मे वरुणः वरुणश्च च मे इन्द्रः इन्द्रश्च च मे द्वष्टा द्वष्टा च मे इन्द्रः इन्द्रश्च च मे धाता धाता च मे इन्द्रः इन्द्रश्च च मे विष्णुः विष्णुश्च च मे इन्द्रः इन्द्रश्च च मे अश्विनौ अश्विनौ च मे इन्द्रः इन्द्रश्च च मे मरुतः मरुतश्च च मे इन्द्रः इन्द्रश्च च मे विश्वे विश्वे च मे देवाः देवा इन्द्रः इन्द्रश्च च मे पृथिवी पृथिवी च मे इन्द्रः इन्द्रश्च च मे अन्तरिक्षम् अन्तरिक्षं च मे इन्द्रः इन्द्रश्च च मे द्यौः द्यौश्च च मे इन्द्रः इन्द्रश्च च मे दिशः दिशश्च च मे इन्द्रः इन्द्रश्च च मे मूर्धा मूर्धा च मे इन्द्रः इन्द्रश्च च मे प्रजापतिः प्रजापतिश्च प्रजापतिरिति प्रजापतिः च मे इन्द्रः इन्द्रश्च च मे इति मे अवंशश्च च मे रश्मिः रश्मिश्च च मे मेधाभ्यः मदाभ्यश्च च मे मेधिपतिः अधिपतिश्च अधिपतिरित्यधिपतिः च मे उपागुंशुः उपागुंशुश्च उपागुंशुरित्युपागुंशुः च मे अन्तर्यामः अन्तर्यामश्च अन्तर्याम इत्यन्तः यामः च मे
ऐन्द्रवायवः ऐन्द्रवायवश्च ऐन्द्रवायव इत्यैन्द्रवायवः च मे मैत्रावरुणः मैत्रावरुणश्च मैत्रावरुण इति मैत्रावरुणः च मे महाश्विनः आश्विनश्च च मे प्रतिप्रस्थानः प्रतिप्रस्थानश्च प्रतिप्रस्थान इति प्रतिप्रस्थानः च मे शुक्रः शुक्रश्च च मे मन्थी मन्थी च मे महाग्रयणः आग्रयणश्च च मे वैश्वदेवः वैश्वदेवश्च वैश्वदेव इति वैश्वदेवः च मे ध्रुवः ध्रुवश्च च मे वैश्वानरः वैश्वानरश्च च मे ऋतुग्रहाः ऋतुग्रहाश्च ऋतुग्रहाः च मे अधिग्राह्याः अधिग्राह्याश्च अधिग्राह्या इत्यधिग्राह्याः च मे ऐन्द्राग्नः ऐन्द्राग्नश्च ऐन्द्राग्न इत्यैन्द्राग्नः च मे वैश्वदेवः वैश्वदेवश्च वैश्वदेव इति वैश्वदेवः च मे मरुत्वदीयाः मरुत्वदीयाश्च च मे माहेन्द्रः माहेन्द्रश्च माहेन्द्र इति माहेन्द्रः च मे आदित्यः आदित्यश्च च मे सावित्रः सावित्रश्च च मे सारस्वतः सारस्वतश्च च मे पौष्णः पौष्णश्च च मे पाद्रीवतः पाद्रीवतश्च पाद्रीवत इति पाद्रीवतः च मे हार्योजनः हार्योजनश्च हार्योजन इति हार्योजनः च मे मैति मे इध्वश्च च मे बर्हिः बर्हिश्च च मे भेदिः भेदिश्च च मे धिष्णियाः धिष्णियाश्च च मे सृजः सृजश्च च मे चमसाः चमसाश्च च मे ग्रावाणः ग्रावाणश्च च मे स्वरवः स्वरवश्च च मे उपरवाः उपरवाश्च उपरवा इत्युपरवाः च मे धिषवणे अधिषवणे च अधिषवणे इत्यधिषवणे च मे द्रोणकलशः द्रोणकलशश्च द्रोणकलश इति द्रोणकलशः च मे वायव्यानि वायव्यानि च मे भूतभृत् भूतभृच्च भूतभृदिति भूतभृत् च मे माधवनीयः आधवनीयश्च आधवनीय इत्याधवनीयः च मे आग्नेध्रम् आग्नेध्रम् च आग्नेध्रमित्याग्नेध्रम् च मे हविर्धानम् हविर्धानम् च हविर्धानमिति हविः धानम् च मे गृहाः गृहाश्च च मे सदः सदश्च च मे पुरोडाशाः पुरोडाशाश्च च मे पचताः पचताश्च च मे वभृतः अवभृतश्च अवभृत इत्यवभृतः च मे स्वगाकारः स्वगाकारश्च स्वगाकार इति स्वगाकारः च मे
अग्निश्च च मे घर्मः घर्मश्च च मे अर्कश्च च मे सूर्यः सूर्यश्च च मे प्राणः प्राणश्च प्राण इति प्राणः च मे अश्वमेधः अश्वमेधश्च अश्वमेध इत्यश्वमेधः च मे पृथिवी पृथिवी च मे दितिः अदितिश्च च मे दितिः दितिश्च च मे द्यौः द्यौश्च च मे शक्वरीः शक्वरीरङ्गुलयः अङ्गुलयो दिशः दिशश्च च मे यज्ञेन यज्ञेन कल्पन्तामृग ऋक् च मे साम च मे सोमः सोमश्च च मे यजुः यजुश्च च मे दीक्षा दीक्षा च मे तपः तपश्च च मरुदुः ऋतुश्च च मे व्रतं व्रतं च मे होरात्रयोः अहोरात्रयोर्वृष्ट्या अहोरात्रयोरित्यः रात्रयोः वृष्ट्या बृहद्रथन्तरे बृहद्रथन्तरे च बृहद्रथन्तरे इति बृहद्रथन्तरे च मे यज्ञेन यज्ञेन कल्पेतामिति कल्पेताम् गर्भाश्च च मे वत्साः वत्साश्च च मे त्र्यविः त्र्यविश्च त्र्यभिरिति त्र्यविः च मे त्र्यवी त्र्यवी च त्र्यवीति त्र्यवी च मे दित्यवाड् दित्यवाड् च दित्यवाडिति दित्यवाड् च मे दित्यौहि दित्यौहि च मे पञ्चाविः पञ्चाविश्च पञ्चाभिरिति पञ्चाविः च मे पञ्चावी पञ्चावी च पञ्चावीति पञ्चावी च मे त्रिवत्सः त्रिवत्सश्च त्रिवत्स इति त्रिवत्सः च मे त्रिवत्सा त्रिवत्सा च त्रिवत्सेति त्रिवत्सा च मे तुर्यवाड् तुर्यवाड् च तुर्यवाडिति तुर्यवाड् च मे तुर्यौहि तुर्यौहि च मे पष्ठवाद् पष्ठवाच्च पष्ठवादिति पष्ठवाद् च मे पष्ठौहि पष्ठौहि च मे मोक्षा मोक्षा च मे वशा वशा च मे ऋषभः ऋषभश्च च मे बेहद् बेहच्च च मे नड्वान् अनड्वान् च मे धेनुः धेनुश्च च मे मायुः आयुर्यज्ञेन यज्ञेन कल्पताम् कल्पताम् प्राणः प्राणो यज्ञेन प्राण इति प्राणः यज्ञेन कल्पताम् कल्पतामपानः अपानो यज्ञेन अपान इत्यपानः यज्ञेन कल्पताम् कल्पताम् व्यानः व्यानो यज्ञेन व्यान इति विअनः यज्ञेन कल्पताम् कल्पताम् चक्षुः चक्षुर्यज्ञेन यज्ञेन कल्पताम् कल्पताम् श्रोत्रम् श्रोत्रं यज्ञेन यज्ञेन कल्पताम् कल्पताम् मनः मनो यज्ञेन यज्ञेन कल्पताम् कल्पताम् वाग् वाग् यज्ञेन यज्ञेन कल्पताम् कल्पताम् आत्मा आत्मा यज्ञेन यज्ञेन कल्पताम्
Namo